बीजबुद्ध्या प्रतिपलमनुकर्षन् येन कीरो निषिद्धः स भवतु मम भूत्यै वाणीते मन्दहासः वाणीते मन्दहासः। परमपूज्याः नानाशास्त्रनदीष्णाः भारतीयविद्यायाः विकासे निरन्तरं संलग्नाः मुख्यातिथिरूपेण सम्प्राप्ताः अध्यक्षाः आचार्याः श्री लोकेशचन्द्र महाभागाः अस्माकं सर्वेषाम् आदर्शरूपाः, न केवलं साहित्यशास्त्रस्य समीक्षकाः, साहित्यपरम्परायां ये विधेयः सन्ति तान् सर्वान् आधृत्य लेखने तत्पराः, अपि तु व्याकरणशास्त्रस्य मर्मज्ञाः विद्वांसः भारतीयविद्यायाः विकासे संलग्नाः, संस्कृतवाङ्मये प्रतिष्ठिताः यावन्तोऽपि पुरस्काराः सन्ति तैः सर्वैः पुरस्कारैः सभाजिताः आचार्याः सत्यव्रतशास्त्री महाभागाः भारतीयविद्याभवनस्य या कार्यप्रणाली वर्तते भवद्भिः सर्वैः श्रुता, तस्याः कार्यप्रणाल्याः तेषां सर्वेषां कार्यक्रमाणां सञ्चालनं येषां मार्गनिर्देशने भवति, अत्यन्तं प्रतिष्ठिताः विनयशीलसम्पन्नाः सुसंस्कारसम्पन्नाः अस्माकं निदेशकाः अशोकप्रधान श्रीमन्तः अशोकप्रधानमहाभागाः अद्य सभाजनीयाः महाकवयः आशुकवयः प्रतिष्ठिताः पंडिताः आचार्याः हरिनारायण दीक्षित महाभागाः अस्माकं शंकराचार्य महाविद्यालयस्य अधिष्ठात्र्यः विदुष्यः वेदविद्यायाः अथ च दर्शनविद्यायाः गवेषिकाः आचार्याः श्रीमत्याः शशिप्रभाकुमार महाभागाः अत्यन्तं मनोहरं येषां सञ्चालनं जेत भगवतः कृष्णस्य छविरूपाः अस्माकम् आचार्याः छवि कृष्ण महोदयाः, अन्ये अत्र सभां मण्डपे सम्प्राप्ताः आचार्याः श्रीमन्तः अवस्थी महाभागाः कुलसचिवाः ओम विकास महाभागाः जवाहरलाल नेहरू विश्वविद्यालय समागताः सुधीर कुमार महाभागाः शिवानंद शर्मा महाभागाः उत्तर प्रदेश संस्कृत संस्थानस्य अन्ये जे अस्माकं पूज्याः भगिनी शशि तिवारी महाभागाः वेद विद्यायाः बहुविधं सम्मेलनम् अत्र या संयोजितम्, अन्ये सर्वेपि संस्कृतस्य तावत् परिपोषकाः सुरभारती संपासकाः अस्माकं मित्राणि सुहृदाः अधिकारिणः छात्राश्च। वस्तुतः अद्य शरत्पूर्णिमायाः अवसरः वर्तते। विदुषां मध्ये इयमेव राशिलीला, यत्र विदुषां सम्माननं भवति, तेषां काव्यस्य चर्चा भवति, तदेव वस्तुतः भगवतस्य लीलैव वर्तते। प्रायः रात्रौ भवति पायसस्य निर्माणम् अति च अमृतपरिपूर्णं चन्द्रमसि स्थाप्य, किन्तु यत्र विद्वांसः भवन्ति तेषां वाग्माधुर्यं यद्भवति तत् सर्वथा सर्वातिशायि भवति इति अस्माकं सम्प्रदायः। आचार्याः अहं स्मरामि वाग्भटेन अथवा भट्टोद्भटेन लिखितमस्ति, द्वे वर्त्मनि गिरो देव्याः शास्त्रञ्च कविकर्म च प्रज्ञोपात्तं तयोराद्यं प्रतिभोद्भवमन्तिमम्। अर्थात सरस्वत्याः द्वे मार्गे स्तः, द्वौ मार्गौ स्तः द्वे वर्त्मनि। एकः मार्गः भवति प्रज्ञायाः, द्वितीयश्च मार्गः भवति प्रतिभायाः। प्रज्ञा किं भवति तत् स्मृति अतीत विषया, स्मृति अतीत विषया मतिरागामी गोचरा, बुद्धिस्तात्कालिकी गेया, प्रज्ञा त्रैकालिकी मता। प्रज्ञायां स्मृतिरपि मतिरपि बुद्धिरपि
एतासां त्रयाणां तत्र समवायः भवति। ते एव प्रज्ञावन्तः भवन्ति येषां स्मृतिः तादृशी भवति। अर्थात् शास्त्रं यदस्ति, शास्त्रगतं यत् पाण्डित्यं भवति तत्तु प्रज्ञाबलेनैव प्रवर्तते। यदि प्रज्ञा वर्तते तदानीमेव शास्त्रस्य अनुशीलनं, संरक्षणम्, अभिवर्धनं च सम्भवति। किन्तु काव्यस्य यः मार्गः वर्तते सः मार्गः अतीव विलक्षणः। तत्र न केवलं प्रज्ञायाः अपेक्षा भवति, ततोप्यधिकं किमपि अपेक्षितं भवति, तद्वस्तु भवति प्रतिभा। यतोहि नवनोन्मेषशालिनी प्रज्ञैव प्रतिभा भवति इति तेषाम् आचार्याणां वचनमस्ति। तो प्रज्ञा एव यदा यदा नवोन्मेषं करोति तदा प्रतिभारूपेण कथ्यते। प्रतिभाबलादेव काव्यम् आगच्छति इति आचार्यैः बहुधा प्रतिपादितमस्ति। मम्मटः वदति शक्तिर्निपुणता लोकशास्त्रकाव्याद्यवेक्षणात् काव्यज्ञशिक्षाभ्यास इति हेतुस्तदुद्भवे। अर्थात काव्योद्भवे शक्तिः मूलं भवति, शक्तिः प्रथमः हेतुः भवति। तदनन्तरं पुनः अभ्यासश्च कीदृशं तत्रापि व्युत्पत्तिः जाता सापि द्विविधा भवति, शास्त्रगता अथ च लौकिकी व्युत्पत्ति। अनन्तरं पुनः अभ्यासः आगच्छति। एतत् त्रितयमपि मिलित्वैव काव्यस्य कारणं भवति। अद्य ये आचार्याः अत्र समागताः सन्ति ते महाकवयः सन्ति। तेषां महाकवित्वविषये आचार्यैः बहुधा उक्तं। न केवलम् एतदेव महाकाव्यं यत् श्रीगुरुमहाराजचरितनामकं काव्यं वर्तते, अपि तु अन्यानपि महाकाव्यानि तैः प्रणीतानि। तेषां तावत् प्रज्ञायापि बलम् अस्माभिः अवलोकितं वर्तते, प्रतिभाबलमपि अवलोकितं वर्तते। चयन प्रक्रियायाम् एकः कश्चन इदानीं यतोहि अस्माकम् अधिष्ठात्री महाभागा या वर्तन्ते सा कथयिष्यन्ति, किन्तु चयन प्रक्रियायां केनचित् विदुषा सदस्यस्य दले ये स्थिताः तावत् अस्माकं कैश्चित् सदस्यैः अयं प्रश्नः उपस्थापितः, अस्मिन् महाकाव्ये किं नूतनं वर्तते, किञ्च पाण्डित्यं वर्तते। झटित्येव, यतोहि चयनसमितेः अध्यक्षः अस्माकं शास्त्रिवर्याः आसन्, झटित्येव तत् महाकाव्यम् उद्घाट्य आचार्यैः दर्शितं। तत्र पश्यन्तु, एतद् यत् पद्यं वर्तते, अस्मिन् पद्ये यः शास्त्रीयः प्रयोगः वर्तते स शास्त्रीयः प्रयोगः प्रायः अन्यत्र न दृश्यते। ये सामान्याः जनाः भवन्ति, कवयः भवन्ति, तेषां काव्येषु एतादृशः प्रसङ्गः न आगच्छति। यः बलवान् भवति, यस्य शास्त्रे वस्तुतः गतिः वर्तते, स एव एतादृशान् प्रयोगान् कर्तुं प्रभवति, न तावत् सामान्यः जनः। तात्पर्यं किं वक्तव्यस्य, वस्तुतः बहु वक्तव्यस्य अवसरः नास्ति। तथापि एतद् महाकाव्यं यद् वर्तते तद् महाकाव्यं तत्र शास्त्रमपि वर्तते, कवित्वमपि वर्तते, उभयमपि वर्तते। अथ च इमे महाकवयः तेषां शास्त्रेपि तादृशी गतिः वर्तते यथा कविरचनायां वर्तते इति तात्पर्यमस्ति। एतेषां तत्र बहवः ग्रन्थाः आसन्, किन्तु अस्य ग्रन्थस्य निर्णये कः हेतुः आसीत् तस्मिन् विषये अस्माकम् आचार्यः कथयिष्यति। अयं यः निर्णयः अद्यतनीयः यः समारोहः, उत्सवः, स्थालीपुलाकन्यायेन एतत् ज्ञापकम् अस्ति। वस्तुतः भारतीयविद्याभवनस्य संस्कृतमादाय ये कार्यक्रमाः प्रचाल्यन्ते तेषां कृते। अत्र यदा पूर्वम् मया बहुवारम् अत्र आगतं, संस्कृतस्य कार्यक्रमेपि मया आगतं, किन्तु तादृशं किमपि तेजः मया नानुभूतं। यादृशं तेजः इदानीम् अनुभूयते कार्यक्रमे संस्कृतं विशेषतः अधिकृत्य। तत्र कारणम् अस्माकं निदेशकानां या दृष्टिः वर्तते, अथ च ये अस्माकं कार्यक्रमं सञ्चालयन्ति, या अस्माकम् अध्यक्षा, अधिष्ठात्री अथवा ये संयोजकाः, एतेषां मिलित्वा अत्र संस्कृतस्य प्रचाराय ये कार्यक्रमाः प्रचाल्यन्ते, तेषु कार्यक्रमेषु कथं तावत् गुणवत्तायाः आधानं मूलं प्रयोजनं वर्तते। भवन्तु नाम ते बहु प्रथिताः विश्रुताः आचार्याः, यदि तेषां रचनायां मौलिकं चिन्तनं नास्ति, मौलिकं कार्यं नास्ति, तदानीं तस्य तावत् पुरस्कारर्हता न भवति। अतएव इदानीं तावत् निर्देशकमहोदयैः उक्तम्, अनेन कार्यक्रमेण
वस्तुतः इयं सूचना भवतां सर्वेषां कृते वर्तते। ये किमपि संस्कृतम् आदाय किमपि लिखन्ति तेषां लेखने तेषां चिन्तने यावत् मौलिकता नास्ति तावत् तेषां कृते अयं पुरस्कारः नास्ति। पुरस्कारस्य नाम कौस्तुभः वर्तते, तर्हि तस्य गुणवत्ता नाम्नापि ज्ञायते। अयं प्रसङ्गः अत्र समागतः। एतादृशान् बहुविधान् कार्यक्रमान् सञ्चालयितुं ते सदा तत्पराः भवन्ति। तेषां मार्गनिर्देशने अन्येपि बहवः कार्यक्रमाः सन्ति। यथा संस्कृतसम्भाषणस्य प्रसङ्गः उपस्थापितः। वस्तुतः सम्पूर्णे विश्वे नास्ति काचित् एवं विधा भाषा या भाषा अनया कयापि भाषा माध्यमेन पाठ्यते। केवलं संस्कृतस्य दौर्भाग्यं संस्कृतं कदाचित् आङ्ग्लमाध्यमेन, कदाचित् हिन्दीमाध्यमेन अथवा प्रान्तीयभाषामाध्यमेन पाठ्यते। संस्कृतस्य अवनयने कदाचित् इयमेव अधमा गतिः, अधमा स्थितिः। संस्कृतस्य विकासे गतिरोधिकं किमपि तत्त्वं वर्तते तद् एतदेव अस्ति यत् अस्माकं ये अध्यापकाः, ये आचार्याः, ये संस्कृतं पाठयन्ति ते स्वयमेव संस्कृतभाषायां व्यवहारं कर्तुम् असमर्थाः सन्ति। अत एव इयं भाषा यावत् व्यवहारभाषा, यथा प्राचीनकाले आसीत् आचार्ययुक्तं ग्रामे ग्रामे पाठशाला, न केवलं ग्रामे ग्रामे गृहे गृहे संस्कृतस्य सम्भाषणम् आसीत्। अस्माकं जीवने मया कदा संस्कृतं शिक्षितं मया न ज्ञायते, यतोहि अस्माकं परिवारे सर्वे संस्कृतम् आश्रित्य व्यवहारं कुर्वन्ति। तेषां व्यवहारे संस्कृतम् आसीत्। अत एव कदापि व्याकरणशास्त्रं वा पठित्वा मया संस्कृतं नाधीतम्। इयं भाषा वस्तुतः अत्यन्तं व्यावहारिकी वैज्ञानिकी च भाषा वर्तते। अवश्यमेव अत्र तावत् अवधेयता काचित् अपेक्षिता भवति, यतोहि इयं देवभाषा अस्ति। अत एव नियमाः केचन सन्ति। नियमेन तावत् इयं भाषा शोभते। तत्र ये नियमं येषां जीवने नियमः नास्ति, संयमः नास्ति, त्यागः नास्ति, तपस्या नास्ति, तेषां कदाचित् अस्यां भाषायाम् आगमने काठिन्यं भवति। किन्तु ये संयमशीलाः सन्ति, नियमपरिचालकाः सन्ति, जीवने त्यागः वर्तते, तपः वर्तते, ते अवश्यमेव यदा संस्कृतम् आश्रयन्ते तेषां कृते इयं भाषा सरला मधुरा च भवति। एतदुक्त्वा अहम् अत्रैव स्वकीयां वाचम् उपसंहरामि। नमस्करोमि, धन्यवादः। जो हि अयम् अवसरः दत्तः तदर्थं तावत् कार्तज्ञं विभर्मि। अथ च ये अद्य सम्माननीयाः आचार्याः सन्ति तेषां कृते वस्तुतः भूयो भूयः प्रणामाञ्जलिं निवेदयामि। नमस्करोमि, धन्यवादः। श्रुतं भवद्भिः। इदानीं अहम् आह्वयामि पुरस्कार परिचयार्थं मानपत्र वाचनार्थं च अस्माकं श्री शंकराचार्य संस्कृत महाविद्यालय अधिष्ठात्री माननीय प्रोफेसर डॉक्टर शशिप्रभा कुमार महोदयां ते अत्र आगत्य पठिष्यति।